श्रीमात्रे नमः श्रीश्यामलानवरत्नमालिकास्तोत्रम् ओङ्कारपञ्जरशुकीम् उपनिषदुद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्यामन्तर्विभावये गौरीं दयमान दीर्घनयनां देशिकरूपेण दर्शिताभ्युदयाम् वामकुचनिहितवीनां वरदां सङ्गीतमातृकां वन्दे श्यामतनुसौकुमार्यां सौन्दर्यानन्दसम्पदुन्मेषां तरुणीमकरुणापूरां मदजलकल्लोलोचनां वन्दे नखमुखमुखरितवीनां नादरसास्वादनवनवोल्लासम् मुखमम्भमोदयतु मां मुक्तताटङ्कमुग्धहसितं ते सरिगमपधनिरतां तां वीणा तां शान्तां मृदुलस्वान्तां कुशभरतां तां, तां।, तां। नमामि शिवकान्ताम् अवटुतटघटितचूलीताडिततालीफलाशताटङ्कां वीणावादनपेलकम्पितशिरसां नमामि मातङ्गीं वीणारवाणुशङ्गं विकचमुखाम् भोजमाधुरीभृङ्गम् करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गम् मणिभङ्गमेचकाङ्गीं मातङ्गीं नौमि सिद्धमताङ्गीं यौवनवनसारङ्गीं सङ्गीताम्बोरुहानुभवभृङ्गीं मेचकमासे चणकं मिथ्या दृष्टान्तमध्यभागं ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये नवरत्नमाल्यमेतत्रचितं रचितं मातङ्गकन्यकाभरणं यः पठन्ति भक्तियुक्तः सः भवेद्वागीश्वरः साक्षात् इति नवरत्नमालिकास्तोत्रं सम्पूर्णम्